इदगं सर्पेभ्यो हविरस्तु जुष्टम् आशेषामेषामनुयन्ति चेदः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमाघमिष्टाः ये रोजने सूर्यस्याभिसर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेष अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि इदगं सर्पेभ्यो हविरस्तु जुष्टम् आशेषामेषामनुयन्ति चेदः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमाघमिष्टाः ये रोजने सूर्यस्याभिसर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेष अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि इदगं सर्पेभ्यो हविरस्तु जुष्टम् आशेषामेषामनुयन्ति चेदः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमाघमिष्टाः ये रोजने सूर्यस्याभिसर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेष अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि इदगं सर्पेभ्यो हविरस्तु जुष्टम् आशेषामेषामनुयन्ति चेदः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमाघमिष्टाः ये रोजने सूर्यस्याभिसर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेष अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि इदगं सर्पेभ्यो हविरस्तु जुष्टम् आशेषामेषामनुयन्ति चेदः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमाघमिष्टाः ये रोजने सूर्यस्याभिसर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेष अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि इदगं सर्पेभ्यो हविरस्तु जुष्टम् आशेषामेषामनुयन्ति चेदः ये अन्तरिक्षं पृथिवीं क्षियन्ति तेन सर्पासो हवमाघमिष्टाः ये रोजने सूर्यस्याभिसर्पाः ये दिवं देवीमनुसञ्चरन्ति येषामाश्लेष अनुयन्ति कामम् तेभ्यः सर्पेभ्यो मधुमज्जुहोमि सर्पेभ्यः स्वाहा शेषाभ्यः स्वाहा दन्तशूगेभ्यः स्वाहा मम आश्लेष नक्षत्रदोषवशाद् सम्भावित समस्तकष्टान् नाशय नाशय सर्वकार्यानुकूल्यधां प्रयच्छ प्रयच्छ सर्वत्र विजयं प्रयच्छ प्रयच्छ आश्लेष नक्षत्रदेवताभ्यः सर्पेभ्यो नमः।